श्रीनीलसरस्वतीस्तोत्रं पठिस्तुवारं बालसुब्रह्मण्यं कलवलपल्लि घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे त्राहिमां शरणागतं सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतं जटाजूटसमायुक्ते लोलदिक्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतं सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तु ते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतं जटानां जटतां हन्ति भक्तानां भक्तवत्सला मोढतां हरमे देवि त्राहि मां शरणागतं ह्रूं ह्रूङ्कारमये देवि बलिहोमप्रिये नमः उग्रतारेण उग्रतारे नित्यं त्राहि मां शरणागतं बुद्धिं <coughs> देहि यशो देहि कवित्वं देहि देवी मे मूढत्वं च देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्द्वन्दिते करुणामयि तारे तारथिनाथस्ये तारथिनाथास्येत्राहिमाम् शरणागतम् अष्टम्याम् चतुर्दस्याम् नवम्याम् यः पठे नरः षण्मासैः सिद्धिमाप्नोति नात्र कार्याविचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनं विद्यार्थी लभते विद्यां तर्कव्याकरणादिकं इदं स्तोत्रं पठित्यस्तु सततम् श्रद्धयान्वितः तस्य सित्रुः क्षयं यान्ति महाप्रज्ञा प्रचारयते पीडायां वापि सङ्ग्रामे जाग्ये दाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न सम्